जय गुरुदत्त। शरीरं सुरूपं तथा वा कळत्रं यशश्चारुचित्रं धनं मेरुतुल्यं मनश्चैनलग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किं कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवः सर्वमेतद्विजातं मनश्चैनलग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किं षडङ्गादिवेदो मुखे शास्त्रविद्या कवित्वादिगद्यं सुपद्यं करोति मनश्चैनलग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किं विदेशेषु मान्यः स्वदेशेषु धन्यः सदाचारवृत्तेषु मत्तो न चान्यः मनश्चैनलग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किं क्षमामण्डले भूपभूपालबृन्दै सदा सेवितं यस्य पादारविन्दं मनश्चैनलग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किं यशो मे गतं दीक्षु दानप्रताप जगद्वस्तु सर्वं करे यत्प्रसादात् मनश्चैनलग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किं न भोगेन योगेन वा वाजिराज न कान्तामुखेनैव वित्तेषु चित्तं मनश्चैनलग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम् अरण्येन वा स्वस्य गेहेन कार्ये न देहे मनो वर्तते मे त्वनर्घ्ये मनश्चैनलग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किं गुरोरष्टकं यः पठेत् पुण्यदेहि यतिर्भूपतिर्ब्रह्मचारी च गेहे लभेत् वाञ्छितादं पदं ब्रह्मसंज्ञं गुरोरुक्तवाक्ये मनो यस्य लग्नम्।